श्रीमन्नारायणीये चतुर्नवतितमं दशकं 94th चाप्टर् तत्त्वज्ञानोत्पत्तिप्रकारवर्णनं बन्धमोक्षस्वरूपवर्णनं भक्तिप्रार्थनावर्णनं च। शुद्धानिष्कामधर्मैः प्रवरगुरुगिरा तत्स्वरूपं परं ते शुद्धं देहेन्द्रियादि व्यपगतमखिल व्याप्तमावेदयन्ते नानात्वस्थौल्यकार्ष्यादितु गुणजवपुः सङ्गतो ध्यासितं ते वह्नेर्दारुप्रभेदेष्विव महदनुता दीप्तता शान्ततादि आचार्याख्याधरस्तारणि समनुमिलच्छिष्य रूपोत्तरारण्यावेदोद्भासितेन स्फुटतरपरिबोधाग्निना दह्यमाने कर्मालिवासनात् कृततनुभुवन भ्रान्तिकान्तारपूरे दाह्याभावेन विद्याशिखिनिन शिखिनि च विरते त्वन्मयी खल्ववस्था एवं त्वत्प्राप्तितोऽन्यो न हि खलु निखिल क्लेशहानेरुपायः नैकान्तात्यन्तिकास्ते कृषिवदगदषड्गुण्य षट्कर्मयोगाः दुर्वैकल्यैरकल्या अपि निगमपथास्तत्फलान्यप्यवाप्ता मत्तास्त्वां विस्मरन्तः प्रसजति पतने यान्त्यनन्तान् विषादान् त्वल्लोकादन्यलोकः क्वनुभयरहितो यत् परार्धद्वयान्ते त्वद्भीतः सत्यलोकेऽपि न सुखवसतिः पद्मभूः पद्मनाभ एवं भावे त्वधर्मार्जितबहुतमसां का कथा नारकाणां तन्मे त्वं छिन्धिबन्धं वरद कृपणबन्धो कृपापूर सिन्धो याथार्थ्यात्वन्मयस्यैव हिममन विभो वस्तुतो बन्धमोक्षौ मायाविद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौतौ बद्धे जीवद्विमुक्तिं गतवती च भिदा तावती तावदेकः भुङ्क्ते देहद्रुमस्थो विषयफलरसान्नापरो निर्व्यथात्मा जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूरदूरे तन्नामाशुद्धबुद्धेर्न च लघुमनसशोधनं भक्तितोऽन्यत् तन्मे विष्णो कृषिष्ठास्त्वयि
कृतसकलप्रार्पणं भक्तिभारं येन स्यामंशु किञ्चित् गुरुवचनमिलत्वत्प्रबोधस्त्वदात्मा शब्दब्रह्मण्यपीह प्रयतितमनसस्त्वां न जानन्ति केचित् कष्टं वन्ध्यश्रमास्ते चिरतरमिह गां बिभ्रते निष्प्रसूतिं यस्यां विश्वाभिरामाः सकलमलहरा दिव्यलीलावताराः सञ्चित्सान्द्रं च रूपं तव न निगदितं तां न वाचं भ्रियासं यो यावान् यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् एवं चानन्यभावस्त्वदनुभजनमेवाद्रिये चैद्यवैरिन् त्वल्लिङ्गानां त्वदङ्घ्रिप्रियजनसदसां दर्शनस्पर्शनादिः भूयान्मे त्वत्प्रपूजानतिनुतिगुण कर्मानुकीर्त्यादरोऽपि यद्यल्लभ्येत तत्तव समुपहृतं देवदासोऽस्मि तेऽहं त्वद्गेहोन्मार्जनाद्यं भवतु मम मुहुः कर्म निर्मायमेव सूर्याग्निब्राह्मणात्मादिषु लसितचतुर्बाहुमाराधये त्वां त्वत्प्रेमार्द्रत्वरूपो मम सततमभिष्यन्दतां भक्तियोगः ऐक्यं ते दानहोम व्रतनियमतपस्साङ्ख्ययोगैर्दुरापं त्वत्सङ्गेनैव गोप्य किल सुकृतितमाः प्रापुरानन्दसान्द्रं भक्तेष्वन्येषु भूयस्वपि बहुमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्णवातालयेश श्रीहरे नमः इति श्रीमन्नारायणीये चतुर्नवतितमं दशकं सम्पूर्णम्।